आदित्ये विश्वा भुवनानि येमिरे यदाते मारुतिर्विशस्भ्यामिन्द्राणि येमिरे आदित्ये विश्वा भुवनानि येमिरे यदा सूर्याममुन्दिं शुक्रं ज्योतिरथायः आदित्ये विश्वा भुवनानि येमिरे इमां ता इन्द्रसुष्टुतिं विप्रायर्तिथिभिः जामिं पदे विप्रातिं प्राध्वरे यतस्य धामानि प्रिये सामीचीनासो अस्वारन् नाभायज्ञस्य दोहना प्राध्वरे सुवीर्यं स्वस्यं सुगव्यामिन्द्रदत्तिनः होतेव पूर्वजित्तये प्राध्वरे इन्द्रस्सुते सुसोमे शुक्रतुं पुनीत उक्त्यम् विदेवृतस्य दक्षासो महान्निशः सप्रातमेव्यो मणिदेवानां सधाने वृतः सुपारशुश्रवप्समस्समप्सुजित् समख्वे वाजा सातय इन्द्रं भराय शिश्विणम् ववानस्सुम्नेन्तामस्सखा आवृते यन्ता इन्द्रगिर्वनो रातिः क्षारति सुन्वतः मन्दानो अस्य परिहिषो विराजसि नूनं तदिन्द्रदद्विनो यद्वा सुन्वन्त इमाहे त्रमाभारा स्वर्विदम् स्तोतायत्ते विचर्षणिरतिप्रशस्ते यद्गिराः वयायिमानो रोहते जुषन्त यत् रत्नवज्जानया गिरशृणुचेदाहितर्वहम् मदेव वक्षिता सुकृत्वाने क्रीडन्त्यस्य सूनृतापो न प्रवदायते अयाध्याय उच्यते पतिर्दिवः